ओम श्री ह्रीं क्लीं ग्लौ गंग गणपतये नम वरभरद सर्वजनमे वजय स्वाहू ह्रीं श्रीं श्रीमात्रेय नम शिवशक्न ओं नम शिवाय ओम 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 श्री गुरभ्यो नम मलचल वेणुगोपालदत्ेय स्वामिने नम ओं श्रम मं झूम श्रम न् ओम नम शिवाय वेणुदत्ताेय नम ओम ऐं द्रौभ्रूँ श्री वेणुदत्लदेव्यय नम ओम ह्रीं रोम रीं रोम विष्णु शक्तये नमः ओम कमलाल श्री मेरु चक्रमो नमः ओम श्री नमः नमः शिवाय श्री शंकराष्टकम् हे वामदेव शिव शंकर दीन बन्धो काशीपते पशुपते पशुपाशवाचनासीन् हे विश्वनाथ भव बीजजनातिहारिन् संसारदुःख दहना जगदीशरक्षा हे वामदेव शिवशङ्करदीनबन्ध काशीपते पशुपते पशुपाशनासीन् सं संसार विश्वनाथ भवबीजनातिहारिं संसारदुःखगहनाज्जगदीशरक्षा हे शिव हे महेश हे विश्वदा हे विश्वदातात जगदाश्रय हे पुरारे गौरी पते मम पते मम प्राणनाथ संसार दुखगहना जगदीश रक्षा हे भंजक विभोगिदेश शूलि हे वेदशास्त्र जनकबंधो हे शोम केुवदेश जगद्विशिष्टा संसार दुख रक्षा गिरी से, गिरी से हे गिरी जा, गिरी से गिरीश गिरीश हे गिरीज गिरीश हे जगद ज जिरीजात देखा हे सर्वभूत जनक प्रमदेश देव हे परिपूजित पाद संसारुःखगना जगदीश रक्षा हे दवा देव वृषभिश कालीपते गणपते गजचर्मवास हे पार्वतीश परमेश्वर रक्षशंभो संसार दुख गगना जगदीश रक्षा हे वीर भद्र भव वैद्य पिनाक पाणे हे नीलकंठ मदनांत शिवा कलत्र वाराणसी पुरपते भवभीति हारिं संसार दुख गगना जगदीश रक्षा हे काल काल चर्व सदा सहाय भूतना हे भूतनाथपवक हे शिनेत्र हे यमांतक योगी वंद्या संसार दुख गहना जगदीश रक्षा हे वेद वेद्य शिशेखर हे दयालो हे सर्वभूत प्रतिपालक शूलपाणी े चन्द्रसूर्यखिरेत्र किदेकरूप संसारदुःखगनान् जगदीशरक्षा श्रीशङ्कराष्टकमिदं योगानन्देन निर्मितं सायं प्रातः पटे नित्यं सर्वपापविनाशकम् इति योगानन्दतीर्थविरचितं त्रिशङ्कराष्टकं सम्पो श्रीशङ्कराष्टकम् रेण्डवभागम् शीर्षजटागणभारम् गरलाहारं। समस्तसंहारम् कैलासादृविहारम् पारं। भववारिदेरहं वन्दे चन्द्रकलो जलपालं कण्ठयालं जगत्रयीपालं कृतनरमस्तकमालं कालं कालस्य कोमलं वन्दे कोपे क्षणखतकामं स्वात्मा रामं संकृति संस्कृतिशोकविरामं श्यामं कारणं वन्दे कटितटविलसितनागं कण्डितयागं महाद्भुतत्यागं विगतविषयरसरागं भागं यज्ञेषु बिव्रतं वन्दे त्रिपुराधिकजनजदनुजान्तं गिरिजाकान्तं सदैव शंशान्तं लीलाविदितकृतान्तं भान्तं स्वान्तेषु देवानां वन्दे कृतकेशं त्रिदशकुलेशं कृतालयावेशम् विगताशेषक्लेशं देशं सर्वेष्टसम्पदं वन्दे करतलकलितपिनाकं विगतजलाकं सुकर्मणापाकं परपदवीतवराकं नाकं गमपोगवन्दितं वन्दे भूतविभूषितकायं दुस्तरमायं विवर्जितापायं प्रमदसमूहसहायं सायं प्रातर्निरन्तरं वन्दे यस्तु पदास्तकमेतद्ब्रह्मानन्देन निर्मितं ने नित्यं पठति समाहितचेत प्राप्नोत्यन्ते सैशैवमेव वा पदम् इति श्रीमत्परमहंसस्वामिब्रह्मानन्दविरचितं श्रीशङ्कराष्टकं सम्पूर्णम् ॐ नमः शिवाय सदाशिवाष्टकं पतञ्जलिरुवाच सुवर्णपद्मिनीतटान्तदिव्यधन्यवासिने सुवर्णपद्मिनी तटन्तदिव्यघन्यवासिनि सुपन्ना पाकनप्रियाय तेजसे अपन्नया विहारिणि पणादरेन्द्रधारिणि सदा नमः शिवाय ते सदा शिवाय शम्भवे सो वर्ण पद्मिनी तदंत दिव्य हन्य वासिनी सुपन्न वाहन प्रियाय सूर्य कोटि तेजसे अपन्नया विहारिणे पणादरेन्द्र धारिणे सदा नमः शिवाय ते सदा शिवाय शंभवे सतुंग भंग जहनुजा सुधाम सुकन्द मौलये पतंग पंकजसु हृत् कृपीतयोनिचक्षुषे भुजङ्गराजमण्डनाय पुण्यशालि बन्धवे सदा नमः शिवाय ते सदा शिवाय शम्भवे चुर्मुखा नौरविंदद गीतभूत चुर्बुजाजा शीर शोभमानूर्त चुर्धार दान चौंडतांडवस्वरूपिणे सदा नम शिवाय से सदा शिवाय शंभव शरिशर प्रकाश मंदसमंजुलाधर प्रवाण श्रेय कल मुक्तर विष्णुपाल सदा नम शिवाय से सदाशिवाय शंभव सहस्रपुंडकूजन सहस्र सहस्रने कलक्ष्युताय भक्ति स मंडल प्रकाश चक्र दायिने सदा नमः शिवाय ते सदा शिवाय शंभवी प्रसाद धाय रम्य पत्र मृद्र बुण, बुण्द्र, मृद्रा बु, धांग पाणये प्रसाद रेन्द्र चापसिं जेने कृतानी लासिने प्रसार जे कृत योनि न न सदा नमः शिवाय ते सदा शिवाय शम्भवे अतिप्रगल्भवीरभद्रसिंहनादगजित श्रुतिप्रभीतदक्षयागभागिराकसद्मनाम् गतिप्रदाय गद्युताखिलप्रपञ्चसाक्षिणे सदा नमः शिवाय ते सदा शिवाय शं भवे मृकण्डु सुगण्डमण्डलस्फुरत्प्रभाजितामृतं शवे अखण्डभोगसम्पलद्दलोकभावितात्मने सदा नमः शिवाय ते सदा शिवाय शम्भवे मधुरिपुविधि चक्रमुक्त्यदेवैरपिनियमार्जितपादपङ्कजाय कनकगिरीशरसशरासनाय तुभ्यं रजत सभापतये नमः शिवाय आलास्य महेश्वराय आलाहलालङ्कृतकन्धराय मीलेक्षणाय शिवाय नमो नमः सुन्दरताण्डवाय इति श्रीहालाशयमाहात्म्ये पतञ्जलिकृत सदाशिवाष्टकं सम्पूर्णम् ॐ नमः शिवाय श्रीसोमसुन्दराष्टकम् इन्द्र उवाच एकं ब्रह्माद्वितीयं च परिपूर्णं परापरम् इति योगीयते वै वेदैस्तं वन्दे सोमसुन्दरम् ज्ञातृज्ञानज्ञेयरूपं विश्वव्याप्तं व्यवस्थितं यं सर्वैरप्यदृष्ट्योऽयन्व्यस्तं वन्दे सोमसुन्दरम् अस्य मेधादिज्ञैश्च यः समाराध्यते द्विजै ददाति च फलं तेषां तं वन्दे सोमसुन्दरं यं विदित्वा बुधः सर्वे कर्मबन्धविवर्जिताः लभन्ते परमां मुक्तिं तं वन्दे सोमसुन्दरम्

रक्षि संभृत क्रम विज्ञान तम वंदे सोम सुंदर यस्मा चापर चपचापरच किंचिवस्व न ईश्वर सर्वूतांदे सोम सुंदर अस्म वेद नमस्त मुकुदराशिद्या तं वंदे सोमसुंदर यणामेण सन्ति सर्वास्प सिद्धिप्रदं शुभं शुभं सर्वप्रदं शम्भुं तं वन्दे सोमसुन्दरं यस्य दर्शनमात्रेण ब्रह्मच्चधिपातकम् अवश्यं नश्यति क्षिप्रं तं वन्दे सोमसुन्दरम् उत्तमाङ्गम् उत्तमाङ्गं च चरणं ब्रह्मणा विष्णुनापि च न दृश्यते यस्य यत्नस्तं वन्दे सोमसुन्दरम् इति श्रीहालास्य माहात्म्ये इन्द्रकृतं श्रीसोमसोमसुन्दराष्टकं सम्पोदम् ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नम शिवाय लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ओम शांति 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 स्वस्ति